संस्कृति जाच अद्यतन संस्कृत दिनस्य विशेष प्रार्थना सभा कार्यक्रमाय आगतेभ्यः सर्वेभ्यः स्वागतं प्रार्थयामः स्वागतं सुस्वागतं अपि स्वर्णमयी लंका नमे लक्ष्मण रोचते जननी जन्मभूमिश्च स्वर्गादपि गरीयसि इति उक्तिः श्रीरामः जन्मभूमेः महत्त्वं प्रतिपादयति अतः स्वदेशं प्रति अस्माकं कर्तव्यस्य पुनस्मरणम् अत्यावश्यकम् अतः प्रतिज्ञावचनं बोधयितुम् अहं दशमी जे कक्षायाः माधवम् आह्वयामि School mission, school savdan. Please take the position for the pledge. Bharatam, Bharatam, Asmakam, Asmakam, Matrabhumihi, Matrabhumihi, Bharatiyaha sarve, Bharatiyaha sarve, Asmakam, Asmakam, Bhratarahe eva, Bhratarahe eva, Matrabhumiriyam, Matrabhumiriyam, Asmakam, Asmakam, Pranebhyo, Pranebhyo, Api, Api, Priyatara bhavati, Priyatara bhavati, Asyaha samriddhau, वयम् सम्मन्याहे वयमस्याः सुयोग्याधिकारेण भवितुम् सदा प्रतिज्ञाना कर्तोमहे वयमस्माकम् मातापितरौ गुरुश्च सम्मानयेम निर्वाचन आयोगेन सोमवासरे कर्नाटक सर्वकाराय सूचना
आचार्यकृताय तेलांगनदेशस्य अमृतपत्रेषु तस्य उपलब्धिना कल्याणकारी योजनानां च प्रकाशनं कृत्वा विज्ञापनं प्रासितत्वा आयोगेन उक्तं यत् एतत् आदर्शम् आचारसंहितायाम् उल्लग्नम् अस्ति। क्रीडावार्ता। आस्ट्रेलिया भारतयोः मध्ये T20 श्रृङ्खलायां त्रयाणां मेलनानां मध्ये भारतं प्रथमद्वयं मेलनं जीत्वा विजयं उद्रयितुं पश्यति यदा तु आस्ट्रेलिया तृतीया क्रीडायां विजयं प्राप्तुं निश्चितः अस्ति। धन्यवाद। मौसमस्य प्रतिवेदनम्। अधिकतम तापमान 27 डिग्री सेल्सियस्य न्यूनतमं तापमान 20 डिग्री सेल्सियस्य आर्द्रता 1.1% प्रतिशतम् वायुवेगः 15 किलोमीटर प्रति घंटा प्रायः मेघयुक्तः। धन्यवादः। धन्यवादः वेदांत तथा श्रीहरि। दीप प्रज्वालनेन ज्ञान तरंगानां आमंत्रणं भवति। अतः ज्ञान दीप प्रज्वालन द्वारा कार्यक्रमस्य उद्घाटनं कुर्वन्तु तथा पूज्य महास्वामिनां शरण कमलयोः पुष्पार्चनं कुर्वन्तु इति अहं प्राचपाला महोदयीं तथा उपप्राचपाला महोदयीं च प्रार्थयामि। दीप ज्योति नमोस्तुते शुभं करोतु कल्याणं आरोग्यं धन संपदः शत्रु बुद्धि विनाशाय दीप ज्योति नमोस्तुते दीप ज्योति परब्रह्म दीप ज्योति जनार्दन दीपो हरति पापानि ज्ञान दीपं नमोस्तुते दीपो नाशयते भ्रांतं धनारोग्यं प्रयच्छति कल्याणाय भवति एव दीपज्योतिर्नमोऽस्तुते शुभं करोतु कल्याणं आरोग्यं धनसंपदः शत्रुबुद्धिविनाशाय दीपज्योतिर्नमोऽस्तुते दीपज्योतिर्पराब्रह्म दीपज्योतिर्जनार्दन दीपो हरति पापानि ज्ञानदीपं नमोऽस्तुते प्रत्येकं कार्यक्रमस्य प्रारम्भः परब्रह्मण आह्वानेन एव भवति तस्य अस्माकं संस्कृतिः संस्कारः च अतः अस्माकं परम्परायाः निर्वहणार्थं वेदघोषं कर्तुम् अहं 7 कक्षायाः ओंकारम् आह्वयामि। दुर्गाणि विश्वा पूश्च पृथ्वी बहुला
विश्वानिनो दुर्गः जातवेद सिंधु नरावादुरिता त्रिपर्शी अग्ने अत्रिमन्मनसा गृणानोऽस्माकं बोध्यविता तनूना पृतुनाजितगुं सहमान मुग्रमग्निगुं भुवेम परमाक्षधस्ता शदति दुर्गाणि विश्वा क्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमीड्योऽध्वरेषु सर्वाच्च होतारव्यश्च सत्सी स्वां चाग्ने तनुवं पिप्रयस्वा सोभ्यै च सौभगमायजस्व गोभिर्दुष्टमयजो निषिक्तम् तवेन्द्र विष्णोरनु सञ्चरेव नाकस्य पृष्टमभिसंवसानो वैष्णवी लोक इह मादयन्ताम् हरि ओ धन्यवादः अस्माकं देवभक्ति बहुधा दर्शयितुं शक्यते एकः अस्ति भरतनाट्यम् भरतमुनिना लिखितं नाट्यशास्त्रं सप्तमी कक्षायाः मन्दिर भरतनाट्यद्वारा सर्वशक्तिमतः दिव्यसानिध्यस्य अनुभूतिं प्रददति तस्याः स्वागतम्
संस्कृतदिनस्य कार्यक्रमाय सभास्थितानां सर्वेषां कृते औपचारिकं तथा हृत्पूर्वकं स्वागतं कर्तुम् अहं दशमी जे कक्षायाः दिव्याम् आह्वयामि। संस्कृतं न केवलं भाषा, अस्माकं परम्पराणां विचाराणां च बहुकालपूर्वस्य अवगमनस्य कुञ्जी अस्ति। जय श्री गुरुदेव। नमः सर्वेभ्यः। अहं दिव्यावी दशमी जे कक्षायाः विद्यार्थिनी संस्कृतदिनस्य सुसन्दर्भे अत्र उपस्थितान् सर्वान् हृत्पूर्वकम् अभिवादयामि। अद्य वयं संस्कृतभाषायाः समृद्धेः अपेक्षया अत्र समागच्छामः। अस्माकं संस्कृतदिनस्य कार्यक्रमाय सर्वान् हृत्पूर्वकं स्वागतं सुस्वागतम्। विशेषतः वैरवैद्य जगद्गुरु पद्मभूषण श्री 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 डॉक्टर बालगंगाधरनाथ महास्वामिना, श्री श्री डॉक्टर निर्मलानंदनाथ महास्वामिना, डॉक्टर श्री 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 प्रकाशनाथ महास्वामिना चरणकमलयोः प्रणिपत्य तेषाम् आशीर्वादान् स्वीकृत्वा प्रांशुपाला श्रीमती डॉक्टर मालिनी एम दत्ता महोदये स्वागतं व्याहरामि। पुष्पगुच्छ प्रदानेन स्वागतं व्याहरन्तु। अहं गणेश भट्ट महोदयं प्रार्थयामि तथा श्रीमती सविता सुवर्णा महोदयम् पुष्पगुच्छ प्रदानेन स्वागतं व्याहरामि। नमः सर्वेभ्यः। धन्यवादः दिव्या। नृत्यं तु प्रकृतेः अभूतपूर्वम् उपहारमस्ति। न सर्वे नृत्यं कर्तुं शक्नुवन्ति, किन्तु दर्शनेन एव वयं मधुरानुभूतिं प्राप्तुं शक्नुमः। अतः अहं सप्तमी जे तथा के कक्षायाः मान्या भार्गवी श्रिया प्रख्या तथा अदित्रीम् आह्वयामि।
सर्वेभ्यो धन्यवाद। यदा भारते विदेशीयानाम् आक्रमणस्य आरम्भः अभवत् तदैव संस्कृतभाषायाः अधःपतनस्य अपि प्रारम्भः जातः। संस्कृतभाषायाः पुनरुत्थानम् अस्माकं हस्ते एव अस्ति। कथमिति शृण्मः नवमी ऐ कक्षायाः सुप्रीत् वर्य। प्रांशुपालमहोदयाय सर्वेभ्यः अध्यापकेभ्यः तथा च सर्वेभ्यः मम प्रियमित्रेभ्यः मम नमस्काराः। अस्मिन् आधुनिके काले किमर्थं संस्कृतभाषा ज्ञातव्या, किमर्थं पठितव्या इति प्रश्नं जायते। तदुत्तरं त्रिधा वर्णनयोग्यं। प्रथमं स्मरणीयं लौकिकज्ञानविषये। यदि कोऽपि व्याधिपीडितः आसीत् तदा चरकसुश्रुतादीनाम् आयुर्वेदग्रन्थानां पठनं योग्यमासीत्। यदि वा राज्यशास्त्रजिज्ञासुः भवति तदा चाणक्यादीनाम् अर्थशास्त्राणां पठनं, यदि वा धर्मजिज्ञासुः मानवयाज्ञवल्क्यादि धर्मशास्त्रपठनं, तथा रसविज्ञानविषये रसतरङ्गिणी इत्यादि ग्रन्थाः, खगोलशास्त्रज्यौतिषविषये सूर्यसिद्धान्तादयः, गणितविषये आर्यभटीयादयः सर्वेपि संस्कृते एव रचिताः। अतः संस्कृतभाषायाम् अनन्यम् एकं ज्ञानभण्डारम् अस्ति। द्वितीयं द्रष्टव्यं धार्मिकज्ञानविषये। चतुर्वेदाः, तेषां ब्राह्मणाः, तेषाम् अरण्यकाः, तेषां च उपनिषदः सर्वेपि संस्कृते एव रचिताः। रामायणमहाभारतौ संस्कृतसाहित्ये चूडामणिरिव वर्तन्ते। महाभारते तु भीष्मपर्वे भगवद्गीता अपि संस्कृते एव रचिता। तथा लौकिकज्ञानं, धार्मिकज्ञानम्, अलौकिकज्ञानमपि संस्कृतग्रन्थेषु लभते। अष्टादशपुराण इत्यादि इतिहासग्रन्थाः अपि संस्कृते एव रचिताः। तथा च अन्येपि सूत्रभाष्यादयोपि संस्कृते एव रचिताः। एतत् धार्मिकज्ञानं न तु केवलं हिन्दुधर्मिणां, बौद्धजैनादयोपि मताः संस्कृते एव ग्रन्थान् रचयित्वा संस्कृतभाषणं कृत्वा लोकप्रियतां मन्वानाः। तृतीयं तु मन्तव्यं भारतदेशविषये। यदा भारतं खण्डीकृतं जनपदाः, महाजनपदाः, अन्ये च बहवः राज्याः इति खण्डीकृतमासीत्, तदापि राष्ट्राद्यन्तम् एका संस्कृतिः, एका च भाषा आसीत्। सा एका भाषा संस्कृतभाषा इव। ततः यदि अखण्डभारतस्य एका पुरातनभाषा अखण्डत्वं सूचयति सा भाषा संस्कृतभाषा एव। अस्माकं राष्ट्रगीता वन्दे मातरम् इति उक्ता, सा गीता अपि संस्कृतभाषायामेव रचिता। ततः यदि अस्माकं भारतमातुः प्रियतमा भाषा यदि एका वर्तते सा भाषा संस्कृतभाषैव। अस्माकं मातृभाषाः अन्याः भवन्ति, हिन्दी वा मराठी वा तमिळ् वा तेलुगु वा मलयाळं वा कन्नडा वा किमपि वा अस्तु, परन्तु तेषां शब्दाः पदाः सर्वेपि संस्कृतेनैव जाताः। ततः अस्माकं मातृभाषा काप्यस्तु, अस्माकं मातृभाषा समाना किं बहुना। अस्माकं मातृभाषा भाषायाः उत्तरा यदि अस्माकं मातृभाषा वर्तते सा भाषा संस्कृतभाषैव। अस्माकं राष्ट्रभाषा, अस्माकं मातृभाषा संस्कृतभाषा, तामेव न ज्ञातवन्तः। तथा च यदि तिरस्कुर्वन्तः तदुत्तरं न राष्ट्रापराधं वर्तते इति अभिप्रायः। भाषणं पूरयितुं स्वलिखितश्लोकद्वयं प्रवक्ष्यामि। वेदभाषा, देवभाषा, मातृभाषा विनोदिनी, सर्वप्रियतमा भाषा संस्कृता वर्धतां सदा। आर्षभाषा, राष्ट्रभाषा, विश्वभाषोत्तमोत्तमा, सर्वभाषाम्बिका भाषा संस्कृता वर्धतां सदा। सर्वेभ्यो धन्यवादाः। जयति संस्कृतं, जयति भारतम्।
स्वस्य अद्भुत प्रदर्शन कर्तुं सप्तमी जे कक्षायाः कुमारी कीर्ति आह्वयामि। पश्यति अग्रतः पश्यति
Thank you.
वाचन शृणुम सप्तमी तथा अष्टमी कक्षाया विद्यार्थी द्वारा यशश्चारुचित्रं धनं मेरुतुल्यं
मनश्चेन लग्नं गुरोरन्ध्रि पद्मे ततः किं ततः किं ततः किं ततः किम् करद्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धवा सर्वमेतद्धि जातम् मनश्चेन लग्नं गुरोरन्ध्रि पद्मे ततः किं ततः किं ततः किं ततः किम् षडङ्गानि वेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेन लग्नं गुरोरन्ध्रि पद्मे ततः किं ततः किं ततः किं ततः किम् विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचारवृत्तेषु मर्तो न चान्यः मनश्चेन लग्नं गुरोरन्ध्रि पद्मे ततः किं ततः किं ततः किं ततः किम् क्षमामण्डले भूप भूपालवृन्दे सदा सेवितं यस्य पादारविन्दे मनश्चेन लग्नं गुरोरन्ध्रि पद्मे ततः किं ततः किं ततः किं ततः किम् यशो मे गतं दिक्षु दानं प्रतापात् जगद्वस्तु सर्वं करेयत् प्रसादात् मनश्चेन लग्नं गुरोरन्ध्रि पद्मे ततः किं ततः किं ततः किं ततः किम् न भोगेन योगेन भावादिराजो न कान्तामुखेनैव वित्तेषु चित्तं मनश्चेन लग्नं गुरोरन्ध्रि पद्मे ततः किं ततः किं ततः किं ततः किम् अरण्येन वासस्य देहेन कार्ये न देहे मनो वर्तते मे त्वदर्थे मनश्चेन लग्नं गुरोरन्ध्रि पद्मे ततः किं ततः किं ततः किं ततः किम् गुरोरष्टकं यः पठेत् पुण्यदेहि यद्भूपतिर्ब्रह्मचारी च देहि लभे वाञ्छितार्थं पदं ब्रह्मसंज्ञं गुरोरुक्तवाक्ये मनो यस्य लग्नम् गीतानाम् उपरि संयोजितस्य अति अद्भुत नृत्यस्य प्रदर्शनं कर्तुम् अस्मान् रञ्जयितुम् आगच्छन्ति अष्टमीकक्षायाः छात्रा सिञ्चना धन्या श्रुति तथा प्रेक्षा
धन्यवादः सर्वेभ्यः। संस्कृतं किमर्थम् आवश्यकम् इति विषये पीपीटी प्रदर्शनद्वारा अस्माकं ज्ञानवर्धनाय प्रयतन्त नवमी ऐ कक्षायाः रिया तथा हर्षवर्धन। The discovery of atoms. So the discovery of atoms was done by Acharya Kanada. He first discovered it before John Latin about 2600 years ago. He discovered it 2600 years before John Latin. So he first saw this atom, he researched it, and then he realized that he had to call it Parmanu, because Parmanu means eternal. So he realized that it was indestructible and invisible. So he called the atom Parmanu. And next, we are talking about the discovery of gravity. So the discovery of gravity was done by Brahmagupta II. He was an astronomer and he researched a lot about gravity. And once when he was sitting, he saw an object falling down straight at a perpendicular 90 degrees on the floor. So he realized that the earth is pulling the object towards the core of the earth. So he also wrote a shloka about it. The shloka means that the objects fall towards the core and the earth is attracting it. Hence, if an object falls, what and void. So next we're going to be talking about plastic surgery. So plastic surgery. Plastic surgery was invented long ago by Sushruta. Sushruta is basically a person who, he was a general physicist, I mean he's a general surgeon, and he did a lot of research about surgeries, and he used anesthesia way before Western countries had even started to know what it was. He used many natural products and he used anesthesia to do plastic surgeries. Thank you. Shri Guru
सर्वेपि नियमान् सम्यक् ज्ञात्वा एव उत्तरं दातव्यम् उपहारं च जेतव्यं प्रणवः तथा प्रणिलः कृपया आगच्छन्तु जय श्री गुरुदेव सुप्रभातं सर्वेभ्यः अद्य अहं प्रणवः अहं च प्रणिलः संस्कृत प्रश्नोत्तरस्य आतिथ्यं कुर्वः प्रश्नाः पौराणिक कथाः विज्ञानं सामान्य ज्ञानं च इत्यादिभ्यः विविध विषयेभ्यः उद्धृताः सन्ति प्लीज अ स्मॉल नोट प्लीज रेज योर हैंड टू आंसर द क्वेश्चन अ माइक विल बी पास्ड ऑन टू यू आई वुड लाइक प्रिंसिपल मैम टू हैंड ओवर द प्राइजेस अतः अग्रे समयहरणं विना प्रश्नोत्तरं आरम्भावः प्रथमः प्रश्नः यथा शिवेन एतेषां त्रयाणाम् असुराणां विनाशः कृतः अतः शिवस्य नाम त्रिपुरारी प्रश्नस्य प्रथमः भागः असुराणां प्राप्तं वरं किम् वाट् वास् द बून् रिसीव् बै दीस् असुरास् It was that he can turn anyone into ash if he wanted. Asamichinam uttaram. Kripaya anya kopi prashnasya uttaram dadatu. Asuranam praptam varam kim? What was the boon received by these asuras? समीचीनम् उत्तरं समीचीनम् उत्तरम् अस्ति यत् त्रयः असुराः सुवर्ण रजत लोहनिर्मिताः त्रीणि नगराणि याचितवन्तः येषां नाशः केवलं वर्षसहस्रस्य मध्यानन्तरं पूर्णं मिलनस्य समये एकस्य बाणस्य उपयोगेन एव नष्टः भवितुम् अर्हति स्म The answer in English is that the three asuras wanted three floating cities made of gold, silver, and iron.
and all the cities will come together once in 1,000 years. And it should, they can only be destroyed with one arrow. Shiva used one the Pashupat Astra to destroy these three forts, cities. Okay. Prashnasya Dvatiya Bhagaha. What is the name of this bow? Eshaha Kaha Dhanuhu. Is the name of the bow Pashupat Astra? इत्यस्य प्रश्नस्य समीचीनम् उत्तरं धनुः नामः पिनाकः अस्ति एतदेव धनुषां श्रीरामः सीतां स्वयंवरस्य समये भगवान् This the name of this bow is Pinaka and this bow was broken during the Swayamvar of Sita and Ram. द्वितीय प्रश्नः एकदा बृहस्पतिः क्रुद्धः आसीत् यतः इन्द्रः तस्य अवाज्ञां कृतवान् अतः सः देवलोकं त्यक्तवान् तदनन्तरम् इन्द्रः विश्वरूपः नाम ब्राह्मणं तस्य गुरुर्भवितुं प्रार्थितवान् विश्वरूपः च अङ्गीकृतवान् यदा विश्वरूपः देवेभ्यो यज्ञं कृतवान् तदा सः असुरेभ्यो अपि नैवेद्यं दत्तवान् यदा इन्द्रेण ज्ञातं सः विश्वरूपस्य त्रिशिरान् छिन्नान् कृतवान् एतदनन्तरं किं जातम् एतस्यां कथायाम् अनन्तरं किं जातं वाट् हेपन्ड् आफ्टर् दिस् Complete the part of the story. Kopi uttaram datum na shaknoti va? Kripaya uttaram dadatu. The sage was actually Shiva in disguise. Shiva got angry and punished Indra, I think. Samichanam Uttaram. So I'll tell the entire story in English now. So after this, the father of Vishwarupa, called Tvashta, he created a yajna for a person to get a son who would defeat Indra. From the yajna that he did, the Putra Kameshti Yajna, Vritrasura was born. He, using his power, he dried up all the lakes. So here, after that, Indra took Maharishi Dadiji's bones and the Devas architect, Vishwakarma, made it into Vajrayudha. So Indra then used the Vajrayudha to kill Vritrasura. अग्रिम विषयं विज्ञानम् तृतीयः प्रश्नः एतद् वाक्यं केन लिखितम् इदं वाक्यं किं सूचयति Who has written this sentence and what does this sentence tell us about छादयति शशीं सूर्यं शशिनं महति च भूचायाम् ओके एतद् वाक्यम् आर्यभट्टेन लिखितम् एतद् वाक्यम् एक्लिप्स् विषये अस्ति चतुर्थः प्रश्नः एकेन सूत्रेण पै अप् टु डेसिमल्स् 31 डेसिमल्स् अनेन श्लोकेन प्राप्तुं शक्यते श्लोकं गोपी भाव
भाग्यमधुव्रातः इति अत्र अत्र भूतश्लोकं when you apply a sutra to the shloka, then we can find out the value of pi up to 31 decimals. Kim etat sutram? Sutram. What is the name of this sutra? Etasya sutrasya prayogah Karnataka Sangeeta Shastri api asti. Kopi janati va? अस्तु समीचीनम् उत्तरम् एतस्य सूत्रस्य नाम कटपयादि सूत्र अस्ति कटपयादि सूत्र अत्र क अस्य सूत्रस् एतत् सूत्रं क आदि नव ट आदि नव प आदि पञ्च य आदि अष्ट इति सो स्टार्टिंग फ्रॉम क there are k until jha there are 9 so k kha ga gha nga has a mapping of 1 2 3 4 5 so accordingly if we see here then gopi bhagya madhuvratah so for ga the value is 3 so that is the first number of pi so same way using that we can find out all the 31 value 31 decimals of pi पंचमः प्रश्नः संध्यावंदने एकं वाक्यम् अस्ति यस्य आंग्लभाषायाम् अर्थः अधः अस्ति तद् वाक्यं किम् ड्यूरिंग द संध्यावंदन देयर इज वन सेंटेंस व्हिच इज यूजुअली चैंटेड हुज मीनिंग इज गिवन बिलो चैंट द सेंटेंस इन संस्कृत द ट्रांसलेशन इज द सन होल्ड्स द अर्थ एंड सेलेस्टियल रीजंस अमंग ऑल हेवनली बॉडीज द सन इज द अट्रैक्टिंग पावर गोपी न जानाति प्रश्नस्य उत्तरम् इदं मित्रस्य जयसि दृष्टो देवस्थानसं समीचीनम् उत्तरम् सो यस व्हेन वी कंटिन्यू दैट देन इट गिव्स मित्रो दाधार पितृ मुतज्रा मित्र कृष्टि समीचीनम् उत्तरम् अभिनन्दनम् धन्यवादः संस्कृतभाषायाः महत्त्वं गीतगायनद्वारा दर्शयन्ति अष्टमीकक्षायाः छात्राः आद्या पार्थ प्रणव प्रणति तथा आन्वी आह्वयामि Thank you.
संस्थानस्य अधिदेवता अस्ति तस्य चरणकमलयोः कालभैरवाश्रकमिति स्तोत्रस्य नृत्यं कर्तुं नवमी कक्षायाः जैनिश्री अदितिम् अवन्तिका तथा मानसीम् आह्वयामि जय श्री गुरुदेव अत्र उपस्थितेभ्यः सर्वेभ्यः मम प्रणामाः प्रांशुपाला महोदयी उपप्रांशुपाला महोदयी शिक्षकगणः तथा मम प्रिय छात्राः संस्कृतस्य प्रचारार्थं प्रसारार्थं च सम्यक् प्रतिष्ठानम् इति एका संस्था अस्ति तत्
बोर्ड एग्जाम मध्ये दशमी कक्षायाः बोर्ड एग्जाम मध्ये यः कोऽपि पूर्ण अंकान् शत प्रतिशत अंकान् प्राप्तवन्तः तेभ्यः छात्रेभ्यः प्रशस्ति प्रदानं करोति। अस्मिन् वर्षे अस्माकं शालातः चतुर्दश छात्राः पूर्णांकान् प्राप्तवन्तः उपहारं च प्राप्तवन्तः। तासु चतुर्दश छात्रासु तिस्रः छात्राः अस्माकं शालायामेव पठन्ति। अहं प्रांशुपालमहोदयं प्रार्थयामि कृपया मञ्चे आगत्य तेभ्यः छात्रेभ्यः उपहारं यच्छतु। कुमारी बी लासप्रिया, कुमारी वरुणमी विनायक कुम्बर, कुमारी नव्या शशिधर गुरुपद्मट् कृपया मञ्चे आगच्छन्तु। बोर्ड एग्जाम मञ्चे mother of all other languages, and we Indians are so proud to have it as in our history and in our background. And today the Sanskrit department, I would like to ask them to come onto the stage, please. Sanskrit department, those who had made it so possible, beautiful program that we could all welcome back. Remarkable thing with the Sanskrit department is they are so very silent, but in the silence they show the remarkable results. The school was so proud when 40 children they had made or they had brought sent them in this subject. So definitely this department working in silence, working in wonders, creating the Sanskrit marvels for our society and making those global citizens alive, those who are becoming the torch bearers of this language to the world. I wish all the students and the teachers, let the enigma and the spirit of Sanskrit be there with us and the days blessed with this language. Thank you so much. And I also take this opportunity, all of you are aware that during this Utsav 2023, our school had not only won the overall championship, but we are also the winners with the second place in the semi-classical dance competition and in the second place in the contemporary dance competition. And there is one man always creating this history for BGS NPS since many years.
But this year, I think we have consolidated that relationship with Mr. Tarun with a huge round of applause. May I request Mr. Tarun to be there on the stage. And we can hold. May I request the teachers on the stage, please, so that we can make this relationship a little more consolidated and strong to continue for the coming years as well. कार्यक्रमं संपूरयामि। जयतु संस्कृतं, जयतु भारतं। धन्यवादः।